वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयम्। सर्वेभ्यो नमः। शुद्धिकौमुदी वर्गे अष्टमे अस्मिन् सत्रे भवतां सर्वेषां हार्दं स्वागतम्। शुद्धिकौमुदी पुस्तकस्य 31तमं पृष्ठम् उत्तरपदे इति शीर्षकं दत्तमस्ति। समासः यदा क्रियते एकं पदं पूर्वपदम् अन्यत् पदं भवति उत्तरपदम्। तत्र उत्तरपदस्य विषये कुत्रचित् अस्माभिः अधिकम् अवधानं दातव्यं भवति। तादृशाः केचन प्रयोगाः अत्र दर्शिताः सन्ति। एते केचन शब्दाः उत्तरपदत्वेन यदा भवन्ति अस्माभिः विशेष अवधानं दातव्यं भवति। वाक्यं लिखति कानिचन पदानि उत्तरपदत्वेन प्रयुज्यन्ते तेषां लिङ्गविषये प्रमादः कृतः दृश्यते कदाचित्, अतः ते अत्र उच्यन्ते। एतादृशानि बहूनि उदाहरणानि सङ्गृहीतानि एव, अत एव तत्र दोषः भवति इति ज्ञात्वा तद्विषये लिखति शुद्धिकौमुदीकारः। तत्र प्रथमम् अस्ति मात्रादयः। मात्रादयः केचन शब्दाः। तत्र प्रथमं मात्रशब्दः एव उच्यते। मात्रं कथं दुष्टः प्रयोगः अस्मदादिभिः क्रियते इति चेत् महाराजस्य एकमात्रः पुत्रः वीरवर्मा। काञ्चित् कथां वयं वदेम सम्भाषणशिबिरे। कश्चन धनिकः आसीत्, तस्य एकमात्रः पुत्रः देवदत्तः। एवं प्रयोगं कुर्मः। अत्र एकमात्रं पुत्रः इति प्रयोक्तव्यं, न तु एकमात्रः इति। किमर्थमिति चेत् मात्रशब्दः नपुंसके मात्रम् इत्येव। सः नियतलिङ्गः। मात्रशब्दः नियतलिङ्गः अस्ति, नपुंसके अस्ति, अतः एकमात्रं पुत्रः। अतः नपुंसके एव तस्य प्रयोगः। तथा हि अमरः मात्रं कार्त्स्ने अवधारणे इति। कार्त्स्न्यं नाम कृत्स्नं सकलम् इत्यर्थे, तथैव अवधारणम् इत्यर्थेपि मात्रशब्दस्य प्रयोगः क्रियते इति। मात्रशब्दः त्रिचतुरेषु अर्थेषु प्रयुज्यते। यथा अवधारणार्थे एकः एव एकमात्रं, क्षणः एव क्षणमात्रम्। एषा अवधारणा, नाम एतद् एवमेव इति क्रियते। एकः एव, द्वितीयः भवितुमेव नार्हति। तस्मिन् अर्थे कथं प्रयोगः? एकमात्रं। यथा पूर्वतनं वाक्यमस्ति, तस्य महाराजस्य एकमात्रं पुत्रः। तथा प्रयोगः एषा अस्ति अवधीरणा। अवधारणा क्षन्तव्यम्, अवधारणा अवधारणार्थे। एवमेव
साकल्यार्थे अपि अस्य प्रयोगः अस्ति। साकल्यं, सकलस्य भावः साकल्यं, सकलमपि तत्र अन्तर्गतं भवति। कथम् इति चेत् कश्चन जनः सः प्राणिमात्रं न हिंसति, तो सकलं प्राणिजातं सः न हिंसति, तत्र साकल्यार्थः अस्ति। पुनः मानार्थेपि प्रयोगः क्रियते। रेखामात्रं, कोशमात्रम्, अत्र तु मात्रच् इति कश्चन प्रत्ययः भवति, ततः सिद्धं भवति मात्रम् इति रूपम्। रेखामात्रमपि क्षुण्णात् आमनोर्वर्त्मनः परं नव्यतीयुः प्रजास्तस्य नियन्तुर्नेमि वृत्तयः इति कालिदासस्यापि प्रयोगः अस्ति। एवं मात्रशब्दस्य विषये उक्तम् अभवत्। अनन्तरमस्ति आस्पदम् इति शब्दः। एषः सन्तोषास्पदः विषयः। कथं प्रयोगं कुर्मः वयम्? एतादृशवाक्यं वदेम। भवतः विचारः सन्देहास्पदः, अथवा यस्य कस्यचित् विषये वदामः, सः जनः हास्यास्पदः अभवत् इति वदामः, किन्तु तथा प्रयोगः न करणीयः। किमर्थमिति चेत् आस्पदशब्दः नपुंसकः। एतद्वाक्यं यदस्ति, एषः सन्तोषास्पदः विषयः, तस्मिन् विषये ग्रन्थकारः लिखति एषः विषयः अथवा विषयोऽयं सन्तोषास्पदम् इति प्रयोक्तव्यम्। एषः विषयः अथवा अयं विषयः सन्तोषास्पदम् इत्येव प्रयोगः करणीयः। आस्पदशब्दः नपुंसके, स च नियतलिङ्गः। अतः विशेष्यभूते विषयशब्दे पुंसि सत्यपि विशेषणभूतः आस्पदशब्दः नपुंसके एव। अतः तस्य विचारः हास्यास्पदः न हास्यास्पदम् अभवत्। सः बालः सर्वेषां पुरतः उपहासास्पदः अभवत् न, बालः अपि सः उपहासास्पदम् अभवत्। अतः आस्पदम् इत्येव नपुंसकलिङ्गे प्रयोगः करणीयः। अनन्तरशब्दः अस्ति प्रायः इति शब्दः। प्रायः, पाठः, समाप्तप्रायः। उत्तरपदत्वेन प्रयुज्यमानः प्रायशब्दः विशेष्य निघ्नः। तत् प्रायः इति एकम् अव्ययमपि अस्ति। प्रायः प्रत्ययमाधत्ते इत्यादिषु प्रायः इति अव्ययस्य प्रयोगः क्रियते। प्रायशब्दः उत्तरपदत्वेनापि प्रयुज्यते। यदा सः उत्तरपदत्वेन प्रयुज्यते तदा सः विशेष्य निघ्नः भवति। विशेष्य निघ्नः नाम वयं जानीमः, विशेष्यस्य लिङ्गं तद् अनुसरति। विशेष्य उत्तरपदत्वेन प्रयुज्यमानः प्रायशब्दः विशेष्य निघ्नः। अतः सः विशेष्यस्य लिङ्गानुगुणं रूपभेदं प्राप्नोति। यथा उदाहरणानि दर्शितानि सन्ति। पुंसि पुल्लिङ्गे पाठः समाप्तप्रायः। 45
निमेषात्मकः अवधिः अस्ति अस्माकं सत्रस्य। तोपि 5 निमेषाः सन्ति। कश्चन पृच्छति पाठः समाप्तो वा इति। अहम् उत्तरं वदामि, पाठः समाप्तप्रायः। पुल्लिङ्गे प्रयोगः कृतः अस्ति। एवमेव स्त्रियां रात्रिः गतप्राया, न समाप्ता, रात्रिः समाप्ता इव, इतोपि किञ्चिदस्ति। रात्रिः गतप्राया स्त्रीलिङ्गे प्रयोगः अस्ति। एवमेव नपुंसकेपि प्रयोगः अस्ति, समाप्तप्रायं कार्यं। कस्मैचित् कार्यकर्त्रे किमपि कार्यं दत्तं भवति। यः दत्तवान् अस्ति सः पृच्छति कार्यं समाप्तं किं? सः उत्तरं वदति समाप्तप्रायं किञ्चिदस्ति। एवमेव कार्यकर्तॄणां मध्ये सम्भाषणे भवति, भवतः अभ्यासः समाप्तो वा? वदामः समाप्तप्रायः अभ्यासः। कार्यं समाप्तं किं? समाप्तप्रायं। भोजनं समाप्तं किं? उत्तरं वदामः समाप्तप्रायं। किञ्चिदस्ति तावदेव, समाप्तप्रायम्। एवं प्रयोगः। प्रायो बाहुल्यतुल्ययोः इति कोशात् प्रायशब्दस्य द्वौ अर्थौ, तौ च बाहुल्ये यथा कमलामोदप्रायाः वनानिलाः इति एकम् उदाहरणं दर्शितम् अस्ति। कथं सन्ति एते? वनानिलाः। अस्मिन् अरण्ये ये वायवः सन्ति, एते वनानिलाः कथं सन्ति इति कश्चन पृच्छति। स उत्तरं वदति कमलामोदप्रायाः। अस्मिन् वायौ, सामान्यतः वायुशब्दः बहुवचने प्रयुज्यते, तस्मात् कारणात् येषु वायुषु कमलपुष्पाणाम् आमोदः, आमोदः नाम सुगन्धः एव अधिकः अस्ति, तस्मात् कारणात् एव कमलामोदप्रायाः सन्ति एते वनानिलाः। अस्मिन् अथवा एतेषु वायुषु कमलपुष्पाणां सौरभः एव अधिकः अस्ति, तस्मात् कारणात् कमलामोदप्रायाः वनानिलाः इति प्रयोगः। अत्र बाहुल्यम् इत्यर्थे प्रायशब्दः। एवमेव तुल्यार्थकेपि प्रायशब्दस्य प्रयोगः अस्ति। कथम् इति चेत् अमृतप्रायं वचनं। कस्यचित् वचनम् अत्यन्तं मधुरं भवति। तत् कथमस्ति इति पृच्छति चेत् उत्तरं वदति भवतः वचनं तु अमृतप्रायं वचनम्, अमृततुल्यं वचनम् इत्यर्थः। एवं प्रायशब्दस्य विषये। अनन्तरमस्ति व्याघ्रपुङ्गवादयः केचन शब्दाः। व्याघ्रपुङ्गवादयः। व्याघ्र, पुङ्गव, ऋषभ, कुञ्जर, सिंह, शार्दूल, नागादयः उत्तरपदत्वेन प्रयुज्यमानाः श्रेष्ठार्थतां व्यञ्जयन्ति। स्मर्तव्यम्, एते सर्वेपि शब्दाः यदा उत्तरपदत्वेन प्रयुज्यन्ते तदा श्रेष्ठार्थकत्वं यच्छन्ति। तदवसरे ते स्वार्थं जहति, जहति इति बहुवचनं परित्यजन्ति। स्वकीयः यः अर्थः अस्ति तम् अर्थम् एते परित्यजन्ति। व्याघ्रः इत्युक्ते अर्थं वयं जानीमः, व्याघ्रः। सो तथैव पुङ्गवशब्दः अस्ति, पुमान्, गौः, पुङ्गवः। एतेषां ये स्वकीयाः अर्थाः सन्ति
तान् स्वकीयान् अर्थान् एते परित्यजन्ति। तर्हि कम् अर्थं यच्छन्ति इति चेत् श्रेष्ठः इति अर्थं यच्छन्ति। तदवसरे ते स्वार्थं जहति, एते तु पुंसि भवन्ति। अंशद्वयं, स्वकीयम् अर्थं तु परित्यजन्ति, उत्तरपदत्वेन यदा प्रयुज्यन्ते तदा श्रेष्ठार्थकं यच्छन्ति। तदा एते शब्दाः उत्तरपदत्वेन प्रयुज्यमानाः पुंसि एव, पुल्लिङ्गे एव। उदाहरणानि यथा पुरुषव्याघ्रः, कस्यचित् जनस्य विषये उच्यते। सामान्यतः विवेकानन्दस्य विषये एतस्य शब्दस्य प्रयोगः क्रियते। विवेकानन्दः पुरुषव्याघ्रः इत्युक्ते व्याघ्रः तत्र नागच्छति, श्रेष्ठः इति तस्य अर्थः। एवमेव कविपुङ्गवः, सर्वेषु कविषु कश्चन श्रेष्ठः अस्ति, तदा प्रयोगः क्रियते एषः कविपुङ्गवः। पंडितर्षभः, कश्चन महान् पंडितः अस्ति, सर्वेषु पंडितेषु सः श्रेष्ठः अस्ति, तस्मिन् अर्थे पंडितर्षभः। कविकुञ्जरः, कविषु एषः महान् अस्ति, श्रेष्ठः अस्ति, तस्मिन् अर्थे एषः कविकुञ्जरः। कपिकुञ्जर शब्दस्यापि प्रयोगः कर्तुं शक्यते एव। पंचतन्त्रकथासु कपीनां बह्व्यः कथाः आयान्ति। कश्चन श्रेष्ठः कपि आसीत् इति वक्तव्यं चेत् कपिकुञ्जरः आसीत् इति वक्तुं शक्यते एव। एवमेव पुरुषव्याघ्रः इव पुरुषसिंहः, नरशार्दूलः, एवं प्रयोगः दृश्यते। एते श्रेष्ठार्थगोचराः इत्यत्र अमरकोशः प्रमाणम्। एते सर्वेपि शब्दाः श्रेष्ठार्थकत्वं यच्छन्ति। प्रमाणं किम् इति चेत् अमरकोशः प्रमाणम्। तथा हि स्युः उत्तरपदे व्याघ्र पुंगव ऋषभ कुंजराः सिंह शार्दूल नागाद्याः पुंसि श्रेष्ठार्थगोचराः इति। इदानीं यदुक्तमस्ति तदेव उत्तरपदं यदा भवति तदा श्रेष्ठार्थं यच्छन्ति, किन्तु पुल्लिङ्गे भवन्ति। एतदत्र स्मर्तव्यं यत् व्याघ्रसिंहादीनां पशुविशेषवाचकत्वम् अत्र नार्थः। व्याघ्रः, सिंहः, कुञ्जरः इति पशुत्वविषये कथनम् अस्माकं न उद्दिष्टमेव, अपितु श्रेष्ठार्थवाचकता एव तदेव तेषां, श्रेष्ठार्थवाचकता एव तेषाम्। व्यवहारे अस्माभिः कस्यचित् विषये वक्तव्यम् अभवत् इति चिन्त्यतां। कश्चन वक्तव्यः, एषः महोदयः पुरुषव्याघ्रः वक्तुं शक्नुमः वयं। पुरुषशब्दः एव भवेत् इति नास्ति। कश्चन उत्कृष्टः कार्यकर्ता अस्ति, एषः कार्यकर्तृव्याघ्रः, कार्यकर्तृसिंहः इत्यपि प्रयोगं कर्तुं कदाचित् शक्नुयाम। किन्तु पुल्लिङ्गता एतेषां सर्वेषामपि शब्दानाम्। अनन्तरमस्ति मतल्लिकादयः शब्दाः अपि प्रशस्तवाचकाः सन्ति। एते केचन विशिष्टाः शब्दाः सन्ति। केवलं संभाषणशिबिरादिक्रमेण ये संस्कृतं पठितवन्तः भवन्ति
तेषां कर्णे एते शब्दाः प्रायः पतिताः न भवन्ति। अतः वदन्नस्मि एते केचन विशिष्टाः शब्दाः सन्ति। एते सर्वेपि प्रशस्तवाचकाः, प्रशस्तम् उत्तमम् इति अर्थं वदन्ति तादृशाः शब्दाः। तद्यथा प्रशस्तः पुरुषः, बहवः पुरुषाः भवन्ति, तेषु एकः पुरुषः अत्यन्तं प्रशस्तः अस्ति। प्रशस्तः पुरुषः पुरुषमतल्लिका, मतल्लिका इति एकः शब्दः अत्र प्रयुक्तः अस्ति। वयं मल्लिका शब्दं जानीयामः, कदाचित् मतल्लिका शब्दं न जानीयामः। अतः वदन्नस्मि प्रशस्तः पुरुषः पुरुषमतल्लिका। प्रशस्तः ब्राह्मणः ब्राह्मणमचर्चिका। मतल्लिका इति यथा शब्दः अस्ति तथैव अन्यः शब्दः मचर्चिका। अतः उत्तमः प्रशस्तः ब्राह्मणः ब्राह्मणमचर्चिका। एवमेव प्रशस्तः मनुष्यः मनुष्योद्धः, मनुष्योद्धः अत्र उद्धः इति कश्चन शब्दः प्रयुक्तः अस्ति। तथैव प्रशस्ता कुमारी कुमारी तल्लजः। कुमारी शब्दः स्त्रीलिङ्गः, किन्तु प्रशस्ता कुमारी कुमारी तल्लजः। प्रशस्तः पंडितः पंडितप्रकाण्डम्। प्रशस्तः पंडितः अस्ति, किन्तु सः पंडितप्रकाण्डः न भवति, पंडितप्रकाण्डम्। इदानीं वाक्यानि लिखितानि सन्ति, पश्यामः। मतल्लिकादयः शब्दाः नियतलिङ्गाः, अतः पुरुषमतल्लिका शब्दः स्त्रीलिङ्गे वर्तमानोऽपि प्रशस्तं पुरुषं द्योतयति। कस्यचित् जनस्य विषये वयम् एतस्य शब्दस्य प्रयोगं कुर्यामः कदाचित्। अयं महोदयः गोविन्दः इति चिन्त्यताम्। एषः गोविन्दः अस्ति, गोविन्दः एषः पुरुषमतल्लिका। मतल्लिका शब्दः स्त्रीलिङ्गे अस्ति, किन्तु तेन उच्यमानः अर्थः यः अस्ति सः गोविन्दः पुल्लिङ्गे एव। अतः पुरुषमतल्लिका शब्दः स्त्रीलिङ्गे वर्तमानोऽपि प्रशस्तं पुरुषं द्योतयति। एतेषु इत्युक्ते मतल्लिका, मचर्चिका, उद्धः, तल्लजः, प्रकाण्डम्, एतेषु शब्देषु प्रकाण्डशब्दः नपुंसके अस्ति। अतः एव एषः पंडितप्रकाण्डम् इति प्रयोगः कृतः अस्ति। एते प्रशस्तवाचकाः इत्यत्र पुनः अमरकोशः प्रमाणम्। तद्यथा मतल्लिका मचर्चिका प्रकाण्डमुद्धतल्लजौ प्रशस्तवाचकान्यमूनी इति अमरकोशः। कथम् अत्र समासः इत्यत्र सुधाख्या अमरकोशव्याख्या वदति। अमरकोशस्य अनेकाः व्याख्याः सन्ति एव, तासु अत्यन्तं प्रसिद्धा अस्ति सुधा इति नाम्नी काचित् व्याख्या। सुधाख्या व्याख्या एवं वदति, मतल्लिकादीनां रूढिशब्दत्वात् प्रशंसावचनैश्च इति सूत्रेण समासः भवति। प्रशंसावचनैश्च इति किञ्चन सूत्रमस्ति। प्रशस्तवाचकाः एकेपि शब्दाः सन्ति चेत् तैः सह समासः भवति इति। कृष्णसर्प वाप्यश्वादिवत् एते नित्यसमासाः तत्रत्यं वाक्यम्। उद्धः तु असमासोऽपि अस्ति इति स्वाम्यादयः, स्वामी इत्यादयः केचन
एवमपि लिखन्ति उद्धशब्दः असमासोऽपि अस्ति इति लिखन्ति इति। भवतु नाम अग्रिमः शब्दः अस्ति, वाक्यम् एवमस्ति, पुरुषाणां पुंगवः अयं सर्वजनप्रियः। पुरुषाणां पुंगवः अयं सर्वजनप्रियः। अत्र पुरुषपुंगवः इति समासं समस्तं रूपमेव प्रयोक्तव्यम्। कश्चन जनः अस्ति, नेता अस्ति, सः पुरुषाणां पुंगवः इति न वक्तव्यम्, सः पुरुषपुंगवः इति समस्तस्य पदस्य एव प्रयोगः करणीयः। पुंगवशब्दः यदा उत्तरपदं भवति तदा एव श्रेष्ठार्थवाचकः भवति। यदि समासः एव न भवति, पुरुषाणां पुंगवः इति प्रयोगः क्रियते चेत् तदा श्रेष्ठार्थकत्वं न ददाति। तस्मात् कारणात् समासः करणीयः एव। समासे अकृते तु तस्य न तादृशं सामर्थ्यं, श्रेष्ठार्थवाचकत्व सामर्थ्यं तस्य न भवति। अतः पुंगवशब्दस्य श्रेष्ठार्थकत्वम् अपेक्ष्यते चेत् समासः करणीयः एव। समासः कृतः चेदेव सः अर्थः सिद्ध्यति। चारुदेवशास्त्रिणः महान्तः वैयाकरणाः महान्तं परिश्रमं कृतवन्तः आसन् ते, विशेषतया व्याकरणशास्त्रविषये। तेपि स्वकीये शब्दापशब्दविवेकग्रन्थे विशेषतया एतादृशचिन्तनं कर्तुमेव ते ग्रन्थद्वयं लिखितवन्तः। शब्दापशब्दविवेकः तथैव वाग्व्यवहारादर्शः इति अन्यदेकं तादृशमेव पुस्तकं। ग्रन्थद्वये प्रायः अनेनैव क्रमेण शुद्धिकौमुदीकारः तानेव अनुसृतवान् अस्ति अनेकेषु विषयेषु। किन्तु चारुदेवशास्त्रिणां ग्रन्थः इतोपि किञ्चित् प्रौढः अस्ति। सन्धिः समासः इत्यादिकं तत्र अधिकमस्ति। अतः अस्मादृशानां सर्वत्रापि बोधः कदाचित् तत्र भवितुं नार्हति, तत्र तत्र क्लेशः भवितुम् अर्हति। येषां किञ्चित् व्याकरणशास्त्रज्ञानमस्ति तेषां तु सुखेन बोधः भवितुम् अर्हति। भवतु नाम चारुदेवशास्त्रिणः अपि स्वीये शब्दापशब्दविवेकग्रन्थे एतमेव आशयं पुष्टीकुर्वन्ति। कमाशयम् इति चेत् पुंगवशब्दः समस्तपदं यदा भवति उत्तरपदत्वेन यदा प्रयुज्यते तदा एव श्रेष्ठार्थकत्वं ददाति इति अर्थं तेपि पुष्टीकुर्वन्ति। अग्रे प्रयोगः अस्ति चरणपादादयः। तेन आचार्यचरणात् विद्या अधिगृहीता। गुरुचरणात् इति वा वदतु, गुरुचरणात् विद्या अधिगृहीता। द्वितीयं वाक्यमस्ति, आचार्यपादः शिष्यम् आशीर्वादेन अनुगृहीतवान्। एतद् वाक्यद्वयमपि अशुद्धम् इति अनन्तरं दर्शयति। आचार्यचरणेभ्यः आचार्यपादाः इति बहुवचनान्तं रूपं प्रयोक्तव्यं वाक्यद्वयेपि। चरणपादादयः तत्पुरुषे समासे उत्तरपदत्वेन प्रयुज्यमानाः बहुवचनान्ताः एव पूजार्हतां द्योतयन्ते, न तु एकवचनान्ताः। अस्माकं सर्वेषां गुरवः सन्ति महाबलेश्वरभट्टाः।
वयं तान् प्रीत्य भट्टपादाः इति वदामः। तत्र पादशब्दस्य कः अर्थः इति चेत् गौरवार्थे पूजार्थे वयं पादशब्दस्य प्रयोगं कुर्मः। यदा पादशब्दस्य प्रयोगः क्रियते पूजार्थे स च शब्दः बहुवचने प्रयोक्तव्यः। तस्मात् कारणात् आचार्यचरणात् विद्या अधिगृहीता इति न वक्तव्यम्, आचार्यचरणेभ्यः विद्या अधिगृहीता। तथैव आचार्यपादः शिष्यम् अनुगृहीतवान् न, आचार्यपादाः शिष्यम् आशीर्वादेन अनुगृहीतवन्तः। बहुवचनस्य प्रयोगः करणीयः। अतः भट्टपादाः अस्मान् बोधयन्ति, भट्टपादाः अस्मदादीन् बोधितवन्तः। एवं बहुवचनस्य प्रयोगः अस्माभिः करणीयः। केचन शास्त्रिपादाः एवं वदन्ति प्रयोगं कुर्वन्ति, भवितुमर्हति। सर्वत्रापि बहुवचनस्य प्रयोगः करणीयः। एतद्विषये वदन्ति वाग्व्यवहारादर्शे चारुदेवशास्त्रिपादाः। अस्य ग्रन्थस्य लेखकः यद्वदन्नस्ति तस्य उदाहरणत्वेन वाक्यम् अत्र एवमेव प्रयुञ्जानः अस्ति। एतद्विषये वदन्ति वाग्व्यवहारादर्शे चारुदेवशास्त्रिपादाः। कथमिति चेत् तत्पुरुषे समास उत्तरपदं चरणशब्दो बहुत्वे वर्तमानः पूजावचनो भवति न तु एकत्वे इति। आहत्य तात्पर्यं वयम् एवं गृह्णीमः। यदि पूजार्थे अस्माभिः पादशब्दस्य वा चरणशब्दस्य वा उत्तरपदत्वेन प्रयोगः क्रियते तर्हि बहुवचनस्य एव प्रयोगं कुर्मः। अस्माकं गुरवः इत्यर्थे गुरुचरणाः, तथैव गुरुपादाः, तथैव प्रयोगः अस्माभिः करणीयः। अनन्तरं द्वौ शब्दौ स्तः वरसरोवरौ मिलित्वा लिखितमस्ति। वरसरोवरौ तत्र प्रथमं वरम् इति शब्दः। वरशब्दः व्यवहारे बहुधा प्रयुज्यते। विविधाः अर्थाः अपि तस्य। तेषु प्रसिद्धाः केचन अर्थाः सन्ति। तपोभिरिष्यते यस्तु देवेभ्यः सः वरः मतः। कश्चन तपः आचरति, देवः प्रत्यक्षः भवति, सः वदति भक्ता तुष्टोऽस्मि वरं वृणीष्व। अत्र यः शब्दः अस्ति वरशब्दः सः पुल्लिङ्गः शब्दः। सः वरः मतः। जामात्रर्थकः विवाहादिषु प्रयुज्यमानाः अन्योपि शब्दः अस्ति। विवाहः भवति तत्र वधूः भवति, अन्यः वरः भवति। निमन्त्रणपत्रं प्रेषयामः, अस्मिन् सु अवसरे भवन्तः सर्वेपि उपस्थाय वधूवरौ आशीर्भिः अनुगृह्णन्तु इति प्रार्थयामहे। वधूवरौ इति वदामः। तत्र वरशब्दस्य यः इतः परं जामाता भविष्यति सः वरः। श्रेष्ठः इति शब्देपि प्रयोगः अस्ति वरः इत्यस्य। तथैव मनाक् प्रियं, स्वल्पं प्रियम् इत्यर्थेपि वरशब्दस्य प्रयोगः अस्ति। एवं बहुषु अर्थेषु वरशब्दस्य प्रयोगः अस्ति। तत्र प्रथमे द्वितीये च अर्थे वरशब्दः पुंसि। प्रथमः अर्थः देवेभ्यः यः प्राप्यते अनुग्रहरूपेण सः वरः पुंसि। तथैव यः भावी जामाता भविष्यति तस्मिन्नर्थे यः शब्दः प्रयुज्यते सः शब्दः अपि पुंसि वरः।
तृतीय अर्थे सः विशेष्य निघ्नः। तृतीयः अर्थः नाम श्रेष्ठः इति यः अर्थः अस्ति तस्मिन् अर्थे वरशब्दः विशेष्य निघ्नः अस्ति। तन्नाम त्रिषु वर्तमानः। चतुर्थे अर्थे सः नपुंसकलिङ्गः अव्ययं च। तथा हि मेदिनी मनागिष्टे वरं क्लीबं केचिदाहुस्तदव्ययम् केचन तत् अव्ययम् इत्यपि आहुः। अतएव किरातार्जुनीये प्रयोगः वरं विरोधोऽपि समं महात्मभिः। विरोधः अपि वरं। विरोधः इति पुल्लिङ्गशब्दस्य प्रयोगः कृतः अस्ति। वरम् इति नपुंसकं तद् अव्ययं। वरं विरोधोऽपि अस्माभिरपि परिशीलितं। कालिदासस्य प्रयोगः आसीत् याज्ञा मोघा वरमधिगुणे नाधमे लब्धकामा। तत्रापि अधिगुणे याचना अपि वरम् इति अव्ययस्य प्रयोगः अस्माभिरपि कृतः एव, स्मृतः अस्माभिः। एवमेव वरमेको गुणी पुत्रः न च मूर्ख शतादपि। एकः गुणी पुत्रः अपि वरं। तत्र सर्वत्र अव्ययत्वेन वा नपुंसकलिङ्गत्वेन वा तस्य प्रयोगः। लौकिकप्रयोगो यथा तस्य सहवासतोपि दूरे स्थितिः एव वरं। केनचित् सह वासः करणीयः, तदपेक्षया दूरे स्थितिरेव वरम्। नमस्ते। प्रक्षालनाद्धिपङ्कस्य दूरादस्पर्शनं वरं। तत्र तु नपुंसके एव अस्ति, अतः क्लेशः नास्ति। अतः एषः प्रयोगः तस्य सहवासतः अपि दूरे स्थितिः एव वरम्। मनाक् प्रियार्थे वरशब्दः एकवचनान्तोऽपि अस्ति। मनाक् प्रियः इत्यर्थे यदा तस्य अनव्ययत्वम् अङ्गीक्रियते तदा। अव्ययत्वं न अङ्गीक्रियते, शब्दत्वेन विशेष्य निघ्नत्वेन भवति, तदा तु वरं हि भुक्तानि तृणान्यरण्ये। अरण्ये तृणानि भुक्तानि अपि वरम् इति प्रयोगः अस्ति। बुद्धचरितस्य किमपि उदाहरणम् अत्र दर्शितमस्ति। वरसरोवरौ इति आरब्धमासीत्, अतः इदानीं सरोवरशब्दविषये किञ्चित् चिन्तनं करोति। सरशब्दः नपुंसके इति सर्वेपि जानन्ति। सरः, सरसि, सरांसि। तस्मात् कारणादेव सरोजं, सरोजाक्षि, सरोरुहम् इत्यादयः शब्दाः आगताः सन्ति। अतः सरोवरशब्दः, सरशब्दः न सरोवरशब्दः किं लिङ्गकः इति पृष्टे नपुंसकलिङ्गकः इति वदेयुः बहवः। वस्तुतस्तु सः पुंसि। प्रसिद्धाः वैयाकरणाः चारुदेवशास्त्रिणः वदन्ति पुंसि एव अयं सरोवरशब्दः प्रयुज्यते लोकाश्रयत्वात् लिङ्गस्य इति। लिङ्गस्य लोकाश्रयत्वं भवति, लोकमाश्रित्य लिङ्गं किमिति निर्धारः क्रियते इति। अतः सरोवरं मया दृष्टं, सरोवरं सुन्दरम् अस्ति इत्यादयः प्रयोगाः असाधवः भवन्ति। किन्तु अत्र सरोवरशब्दः पुंसि इत्यत्र प्राचीनः प्रयोगः कोऽपि दर्शितः न दृश्यते। तथापि शुद्धिकौमुदीकारः तेषां चारुदेवशास्त्रिणां वचनमेव उदाहृत्य पुंसि एव प्रयोगः वरम् इति अभिप्रैति। प्रायः अस्माभिरपि तस्यैव अनुसरणं करणीयं भविष्यति। तदनन्तरं तु
मल्लिकागोपालशब्दः पुंसि वा इति कश्चन विचारः आरभ्यते। आधुनिककाले महिलानां नामानि यदा उच्यन्ते विशेषतया पत्युः नाम अपि तत्र योजयित्वा स्वीयं नाम कथयन्ति भगिन्यः महिलाः। निर्मला सीतारामन् महोदया अस्ति इत्युक्ते अग्रे यद् प्रयुज्यते प्रायः पत्युः नाम भवति। एतादृशशब्दानां प्रयोगः कथम् इति कश्चन प्रश्नः अस्ति। एतत् किञ्चित् अधिकं समयम् अपेक्षते, अतः अग्रिमसत्रे तस्य विवरणं करिष्यामि। नमो नमः।